बीजा सोमवारनी पूजन आरती अस्तो वृक्षालनम पुनश्च पूजियेत अजय फूल लई चंदन में बोડીને ચડાવી દયો પૂજન અર્ચન કરી રહ્યા છે પુનશ્ચ ને પૂજીયेत चंदन में बोડીને ભગવાન ઉપર ચડાવો હળો અભિષેક ભાઈ પેલા હે ને ડોલ બધે पे भरेली है ना क्या हाँ હવે વચ્ચેની આંગળી છોડલી ઈશ્વર મહાદેવ મંદિર માણાવદરના સોમવારના બીજા સોમવારની રાત્રિની ઝલક છે આપ નિહાળો છો વિપ્રદેવ દેવોના દેવ મહાદેવ પૂજન અર્ચન કરે છે પ્રચંડની બાજુની આંગળી બે મહાદેવ ओम परमाणिते परमणाचार्यामि सोमस्वाराजामि अमृतम्मा चारुचंद्रावतंस रत्नाकल्पोज्वलांगं प्रसगोरा भीतिहस्तं प्रसन्नासेन समस्तास्तु तममृगणे व्याघकृत्ते वसानं विश्वाद्यं विश्वबीजं निखिलवयरं पंचवक्त्राय सामसदा शिवाय नीलकण्ठं मृत्युञ्जय महादेवाय नमः शिवजीवनवो ध्यानं समर्पयामि हलो अभिषेक करवाना है आओ चंची देवो हवामहे निधेनात्वा निधिपदेवो हवामहे वसुमम आहमदानि गर्भध्वमात्मदासि गर्भध्वम् गायत्री दशु जगत्यनुष्टपन्त्यासः बृहदुश्रिया ककुसुचिभिः सम्यं दद्वा विपदा जात विपदा त्रिपदा जात षट्पदा विछन्दा जात छन्दाः सोदिते सम्यं दद्वा सोमाः स आवृतः स ब्रह्माण्डकयः सप्तदेव्याः पूर्वे कावन्तारस वीरा अन्वाले वीरेरभ्योरस्मिन्ना जगतो दूरमुदैरे वन्दत सुप्तस्य तदेवेरे दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि यस्मिन् चितको सर्वमोदं प्रजानं तन्मे मनः शिवसङ्कल्पमस्तु आरतिरस्मानि जन्मनुष्याने नीयते धीसुभिर्वाजिन इव प्रतिशञ्जतिरञ्जन् तन्मे मनः शिवसङ्कल्पमस्तु यामहे सुगणि भूतानि त्रिपादस्याभृतं देवी त्रिपाण्डोर्वे उदयपुरखः बाणोषेः भवति पुनः ततो श्यामशासनान् स्वने अभितो विराट जायत विराजो अधिपुरुषः स जातो अत्यर्च्यता पश्चात् भूमिमको पुरः तस्माद्यज्ञा सर्वहुतः सम्पृथराज्यं महापसोतं जग्रीवाय जग्ना सर्वहुतरे च सामानि जग्निरे छन्दाब्दोषे जग्निरे तस्माद्यजुस्तस्माद् जायत